පටිච්චයන්ති අවත්වා ධම්මපල තේරම් පටිච්ච වදනම් පන න යුත්තන්ති අහං මඤ්ඤාමි තස්මා පඨම ධර්මයේ මහා අටකථාචාර්ය බුතස් බුද්ධඝෝසාචාර්යස් තේරම් පටිච්ච බුද්ධඝෝසාචාර්ය තේරම් පටිච්ච යංකින්ති වත්තු මිත්තාමි බුද්ධඝෝසාචාර්යෝ ලංකාදීපං ආගන්ත්වා මහාවිහාර පරිවේණි සිහල භාෂං උග්ගණිත්වා සිහල අටකතායෝ පටිත්වා පාලි අටකතා රචිත භාවං සබ්බේමයං ජානාම महाविहारवासी महातेरा बुद्धघोषाचार्यस् पटमतरमेव सियालट्टकथा न अददि अददिंसि कस्मा सोपानतेरो जम्बुदीपतो आगतो तस्मा तत्स ज्ञान उपपरिक्कितुं महाविहारवासी महातेरा परिक्खणं अकांसु සම්පටිච්ච සබ්බේමයන් ජානාව සෝපන තේරෝ මහවිහාරවාසී මහතෙරේ දින්නනයින අන්තෝජටා බහිජටා ගාතායි සල්ලක්කෙත්තා විසුද්ධි මග්ගන්නාම මහා ප්‍රකරණං රචිත භාවං සබ්බේමයන් ජානාව අතාපරභාගේ සෝපන මහතේරෝ දීඝනිකායාදී ගාන්තානි පටිච්ච अट्टकथायो रचित भावांच सभ्यमयां जानाम बुद्धघोषाचार्य महातेरो अत्तानी अट्टकथा अत्तनो अट्टकथा क्रिया निट्ठापयित्वा पुनः जांबुदीपागतो पच्चा धम्मपालतेरो अत्तनो අට්ටකතා කිරියන් ආරම්භිත භාවං මයං ජානං හේ විදුනෝ චත්තාරෝ ධම්මපාලාචාරිය භවිසුන්තිදී කේති පණ්ඩිතා වදන්ති තේසු ආචාර්ය නාම ගහිතු ධම්මපාලත්තේරෝ පාලි පාලි අට්ටකතා රචයීති අහමඤ්ඤාමි අනේපන ධම්මපාලාචාර්ය තේබන ජම්බුදීපේච ශ්‍රී ලංකා දීපේච වසින්සූති පඬිතව දන්ති නාලන්දා නාම මහා නිකිල විශ්වවිද්‍යාලේ උපකුලපති බුහුතෝ ධම්මපාලාචාර්යෝ පන න ආචාර්ය ධම්මපාලත් තේරෝති දත්තබ්බා अपरे तुल्लधम्मपालाचार्योच महातेरं पठिच्च केजी वदन्ति सोपन महातेरो आचार्य धम्मपालतेरो कांचीपुरवासिनो कांचीपुरं पन अतीते सोगत जनपदन्ति दट्टब्बं कल्याणी शिलालेखने चपट तेरेन सद्दिं कांचीपुरवासी आनंद तेरोपि श्यामरट्टं गतित भावं आगतमेव सोपन महातेरो धम्मपालाचार्यो भद्रतीर्थ विहारे पब्बजितो भद्रतीर्थ विहारे पब्बजित्वा मागदीपासं उग्गणित्वा सो श्रीलंका दीपं आगत्वा महाविहारे वसन्तो अट्टकथा रचयति पंडिता मन्यन्ति एकच्छे पंडिता वदन्ति धम्मपाला तेरो लंकादीप न आगच्छि सोपन महातेरो जम्बुदीपे वसन्तो अट्टकथा रचयति केति पंडिता वदन्ति सब्बे पंडिता तं कारणं न पतिगण्हन्ति धम्मपालतेरो परमात्त दीपनीनाम
विशेष नाम गहितो अट्टगतायो रजितो तस तेरस सब अट्टगतायो कुद्दग निकाय गंदानी आरब रचित भावं सब्बे मयं जानाम हे विदुरो पश्चत इमान रूपकंड तं दासितुन सत्ता महा अट्टगताचार्य धम्मपाल तेरस किच्चानि सोपन महातेरो इमानी अट्टगतायो रजितो परमात्त दीपनी नाम किति उत्तर अट्टगता परमात्त दीपनी नाम उदान अट्टगता परमात्त दीपनी नाम चर्यापिट अट्टगता परमात्त दीपनी नाम तेरगात अट्टगता परमात्त दीपनी नाम तेरगात अट्टगता परमात्त दीपनी नाम विमानवत्तु अट्टगता परमात्त दीपनी नाम पेदवत्तु अट्टगता सब्बे सब्बा इमा अट्टगतायो परमात्त दीपनी नाम गहितो होन्ति तथापि नित्तिप्पकरण अट्टगतापि आचार्य धम्मपाल तेरस किच्छन्ति पंडिता वदन्ति सोपन आचार्यो न केवलं अट्टगताचार्यो अम्हाकं सोगत पुस्तकेषु आगत कारणा नयन धम्मपालाचार्यो पन टीकानां साहित्यांगे आरंभको होति इमं कारणं पन विशेषतो दट्टब्बा कस्मा बुद्धघोषाचार्यो लंकादीपं आगत्वा अट्टकथाकरणं पाली अट्टकथाकरणं आरभति धम्मपालाचार्यो लंकादीपं आगत्वा अट्टकथायो च रचयित्वा अन्येपि साहित्यांगानि च आरभितभावं विशेषतो दट्टब्बा एतं कारणं पन विशेषं सोपन महातेरो परमात्त मंजुसानां विशुद्धिमग्ग टीकाच लीनत्तप्पकाशनी नाम दीघनिकाय टीकाच लीनत्तप्पकाशनी नाम मध्यमनिकाय टीकाच लीनत्तप्पकाशनी नाम संयुक्तनिकाय टीकाच आदिवासेन टीकाग्रन्थान् रचितो तम्पनाचार्यो अंगुत्तरनिकाय टीका न रचित भावात् दट्टब्बा अंगुत्तरनिकाय टीका वन लंकादीपे महातेरो लंकादीपे सारिपुत्तातेरो रचयति सब्बेमयं जानाम कस्मा सारिपुत्तातेरो अंगुत्तरनिकाय टीकाय दिमुलागल सारिपुत्ततेरस वंदित्वा तं अट्टगतं आरभति तस्मा तंपन सारिपुत्ततेरस अट्टगताति दट्टब्बा टीकाति दट्टब्बा बुद्धघोषाचार्योच धम्मपालाचार्योच सब्बेपि आचार्या महाविहारवासीना अनुमतिया अट्टगता च टीका च रचितभावं दट्टब्बा इमानि पणकाराणि पश्यतावसो इमान् रूपकण्ड इमस्मिन् रूपकण्डी अम्हाकं आचार्या कथं महाविहार वासीनां अनुमतिया अट्टगता रचयिंसीतुति बोधितुं सत्ता विभाज्यवादीन वादी मंडलं ओतारित्वा आचार्या अनभाचित्तान्ते सकसमयं अवोक्कवन्ते परसमयं अनायुहन्ते सुत्तं अपटिबाहन्ते विनयं अनुलोमन्ते महापदेशे ओलोकन्ते धम्मं दीपेन्देन अत्तं संघान्तेन तमेव अत्तं पुनरावर्तयित्वा अपरेपि पर्याये निर्दिशन्तेन हे विदुनो सब्बे अट्टगताचार्या इमानि कारणानि गहित्वा महाविहारवासिना भिक्खूनां अनुमतिया अत्तनो गन्तानि रचयितभावं दट्टब्बा अनेन कारणेन धम्मपाल तेरोपि बुद्धघोषाचार्य महातेरस्य नयं गहितब्बन्ति दट्टब्बा तथापि धम्मपालाचार्यो बुद्धघोषतेरस्य पच्चा समनोति गहितुं न युत्तम् धम्मपालाचार्यस्य मूलग्रन्थानि पण
एतानि कारणा पिज विमांसितुं युत्तं आचार्य धम्मपालत्तेरो विशेषतो पौराणट्टगतं पठित्वा अत्तनो अट्टगतायोच टीकायोच लिखितभावं ज्ञातुं शक्ता न तु इत्थगं पौराणट्टगताच पुराणाचार्याच मतानि गहित्वा सोपन आचार्यो अत्तनो गान्तानि रचयिंसूति दट्टब्बम् एकं कारणं वदितुं युद्धन्ति मन्यामि कमतुमेव अन्ते धम्मपालाचार्यो अत्तनो विवरणानि दर्शिन्तो न अत्तनो मतिया दर्शितुति एकं कारणं दर्शितुं युत्तं तथापि बुद्धघोषाचार्यो यानि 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 कानिचि कारणानि गहित्वा अत्तनो मति सदृशं तानि दर्शितम् एकम् उदाहरणं दर्शितुमिच्छामि सूकरमध्वं पठिच्छति बुद्धघोषाचार्यो अत्तनो गान्तेषु बुद्धघोष एवं विवरति सो अत् सूकरमध्वान्ति नाति तरुणस्य नाति जिन्नस्य जट्टसूकराच्च पवत्तमांसम् बुद्धघोषाचार्यो मूलग्रन्थं अदर्शित्वा अत्तनो मति सदृश वशेन एतं कारणं दर्शितं तथापि धम्मपालाचार्यो एवं विवरति सूकरमध्वान्ति सूकरस्य मुद्ध सिनिद्ध पवत्तमांसन्ति महाट्टगताय उक्तम् धम्मपालाचार्यो मूलग्रन्थं दर्शित्वा यानि यानि कारणानि दर्शितभावम् अनेन कारणेन ज्ञातुं शक्ता अपरांपि कारणं उद्दमिच्छामि धम्मपालाचार्यो च संवर्णनानि पठमतरमेव बुद्धघोषाचार्यस्य पच्चा अट्टगता रचनं आरभित्वा तथापि धम्मपालाचार्यो इमानि च संवर्णन नयानि दर्शिता संबंधतो पदतो पद विभागतो पदत्ततो अनियोगतो परिहारतो इमानि कारणानि सुवंग दीघनिकाय टीकाय आगतमेव बुद्धघोषाचार्यो अट्टगता रचयन्ते इमानि कारणानि दर्शि तथापि धम्मपालाचार्यो इमानि कारणानि दर्शित्वा टीका रचित भावं ज्ञातुं शक्ता मम निगमनं पन एतानि कारणानि निस्साय सोपन तेरो बुद्धघोष तेरस ऊन पोरुकोति वत्तुं न शक्ता हे विदुनो ओदहत तव मनं अयं दर्शित कारणैः पदैः च व्यञ्जनैः च अत्तैः च धम्मपाल आचार्य धम्मपाल तेरो बुद्धघोषाचार्यस्य ऊन पोरुकोति वदितुं न युत्तं तस्साचार्य तस्साचार्यस् महान्तं सेवं निस्साय तस्स नामं सदा समृद्धब्बं सोपन महातेरो अत्तनो मतियाच महाविहार अनुसारे महाविहार भिक्खूणां अनुमतिया अत्तनो अट्टगता रचि सोपनेन ऊनपूरको सोऽपि तेरोऽपि महाट्टगतेति योचि वदितुं युत्तान्त्यहं मन्यामि सब्बे सत्ता भवन्तु सुति तत्ता सुखी होतु आयस्मा आयस्मा गोलदिनी पञ्चारत्नोऽपि पालिभाषाय च विशेषवशेन पालिघट्टकथाय विशारदो भवति अहम् एताम् अभियाचितुम् इच्छामि